वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धम् सारवद्विश्वतोमुखम् अल्पाक्षरं संदिग्धं अल्पाक्षरमसन्निग्धं सारवद्विश्वतोमुखम् सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। हस्तोभमनवद्यं च अस्तोभमनवद्यं च सूत्रं सूत्रं सूत्रविदो सूत्रविदो विदुः विदुः। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते उक्तानुक्तादुरुक्तानां चिन्ता उक्तानुक्तादुरुक्तानां चिन्ता यत्र यत्र प्रवर्तते प्रवर्तते तं ग्रन्थं वार्तिकं प्रागुः वार्तिकज्ञा मनीषिणः। तं तं ग्रन्थं ग्रन्थं वार्तिकं वार्तिकं प्राहुः प्राहुः वार्तिकज्ञानमनीषिणः वार्तिकज्ञानमनीषिणः। प्रत्यया शिवसूत्राणि आदेशा आगमस्तथा प्रत्ययः प्रत्यया शिवसूत्राणि शिवसूत्राणि आदेशा आदेशा आगमास्तथा आगमास्तथा धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः। पाठो धातुपाठो गणपाठः गणपाठः उपदेशाः उपदेशाः प्रकीर्तिताः। प्रकीर्तिताः। अद्यापि दक्षिणमूर्ति स्तोत्र कक्षा संस्कृत एव अभवत्। द्वितीय कक्षा संस्कृत एव प्रथमा ध्यानश्लोकस्य विवरणं कृतवान् संस्कृत एव। मौनव्याख्या प्रकटित परब्रह्मतत्त्वम् इति श्लोकः अस्ति किल, दक्षिणामूर्ति ध्यानश्लोकः, तस्य विवरणं व्याख्यानं भाषा व्याख्यानं संस्कृते एव कृतवान्। अद्यापि यदि समयः अस्ति चेत् कृपया श्रूयताम्। श्रुत्वा वदतु अवगम्यते वा न। भवतु। अथ तृतीयोऽध्यायः प्रथमः पादः। अथ तृतीयोऽध्यायः तृतीयोऽध्यायः प्रथमः प्रथमः पादः। पादः। संस्कृते 26 का संज्ञा कथं वदति संस्कृते? 26 नंबर षट्विंशतिः षड्विंशतिः। षड्विंशतितमस्तोत्रम् हेतुमति च हेतुमति च। हेतुमति च। Last class we stopped with the sutra 25. संस्कृते कथं वदति? वदतु।
पञ्चविंशतिः पञ्चविंशति Last class we stopped with the 25th sutra. पूर्वं पूर्वं पूर्व वचनकाले कक्षायाम अथवा गतवर्गे पूर्वकक्षा पूर्वकक्षायाम अथवा पूर्ववर्गे पूर्वकक्षायां अध्यापकात् we stopped with the 25th sutra. पूर्वं कक्षायां पूर्वकक्षायाम अथवा गतवर्गे गतकक्षायाम गतकक्षायां पञ्चविंशति सूत्रे वयं सूत्रपर्यन्तं वयं पठितवन्तः. वाचस्पति पठितवन्तः, पठितवान्, पठितवन्तौ, पठितवन्तः किल. वयम् अपठाम गतवर्गे 25तम सूत्रपर्यन्तम् अपठाम, पठितवन्तः. अद्य 26तम सूत्रतः पठनं कुर्मः. गतवर्गे 25तम सूत्रं तत्र सूत्रपर्यन्तं पठितवन्तः. तत्रैव विरामः कृतः अस्माभिः. अद्य 26तम सूत्रतः पठनं कुर्मः. हेतुमति च कण्वादिभ्यो यक् विपूधूपविच्छिपनिपनिभ्य आयः ऋतेरीयं कमेर्णिं आयादय आददातु केवा सनाद्यन्ताः धातवः शतासीलृटोः तिब्बकुलं लेटी कास्प्रत्ययादाममन्त्रे लिटि इजादेश गुरुमतो नृच्छः दयायाश्च उषविदजागृभ्योऽन्यतरस्याम् बीह्रीभृहुवांश्लवच्च पृञ्चानुप्रयुज्यते लिटि विदां कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां व्रजनयां चकयां रमयां कफ्भावयां क्रियाविदामकृन्निति छन्दसि श्लीलुङि श्लेयेसि च शलैकुपदादनिडक्सः श्लेषालिङ्गने नदृशः निश्रीदृसृभ्यकर्तरि चङ् विभाषाद्धेष्व्योः गुपेश्छन्दसि इति 55तम सूत्रपर्यन्तम्. आगामी कक्षायाम् 51तम सूत्रात् आरभ्य 75तम सूत्रपर्यन्तं किं पठिष्यामः, पठनं करिष्यामः. भवतु एतत् वदतु, गतवर्गस्य विषयः कः?
गतवर्गे किं विषये चर्चां कृतवन्तः? कः विषयः गतवर्गस्य? दिवद्भ्यः दिव्यादिभ्यः दिवादि दिव्यादिभ्यः गणः दिवादि गण विषये चर्चा अभवत्, डिस्कशन हैपेंड। गतवर्गे वयं अनुपादः दिवादिगण धातूनां विषये चर्चां कृतवन्तः। सिंपल। We discussed, चर्चा discussed, or we read, पठितवन्तः दिवादिगण धातूनां विषये with regard to the dhatus of the divadi conjugation, right? Speak, tell like that. Don't literally do it become complicated. दिवादिगण धातूनां विषये गतवर्गे चर्चां कृतवन्तः। अद्य किं कुर्मः? अद्यापि अद्यापि टुडे आल्सो अद्यापि अद्यापि दिवादिगण विषये एव दिव्यादिगणः धातूनां विषये एव चर्चां कुर्मः। अद्यापि आगामि कक्षायामपि दिवादिगण धातोः विषये एव चर्चा भविष्यति किल? भवतु। दिवादिः इति गणः कथमगणः दिवादिगणः? कति गणाः सन्ति धातुपाठे अथवा धातवः कस्मिन् गणे अथवा कति गणे विभक्ताः सन्ति धातवः? कति गणाः सन्ति वदतु? 10 गणाः। 10 गणाः सन्ति। संस्कृतभाषायां कति धातवः सन्ति? कति धातवः सन्ति भाषायां? प्रायेण वदतु। 2,000 धातवः सन्ति। ते धातवः 10 गणे विभक्ताः सन्ति किल? समानेन इति किम्? अप्रोक्सिमेट् न प्रायेण न तु प्रायेण 2,000 धातवः सन्ति। ते 10 गणेषु विभक्ताः सन्ति, डिवाइडेड इन्टु 10 कॉन्जुगेशन्स। तत्र प्रथमगणः अभवत् दिवादिगणः। तद्विषये विस्तारेण चर्चा कृता अस्माभिः, वा न वा? कृतं वा न वा? कृतं वा? आम् कृतवन्तः किल? दिवादिगणविषये विस्तारेण चर्चा कृता किल? आम् कृता। कृत्वा अनन्तरं दिवादिगण इत्युक्ते चतुर्थगणविषये चर्चा आरब्धवन्तः वयं। दिवादिगणस्य प्रथमधातुः दिव् धातुः, तद्रूपं सार्वधातुकरूपाणि अनन्तरं पश्यामः। तत्रापि यथा दिवादिगणे अत्रापि धातोः द्विप्रकारं विभज्य अजन्तदातः अलन्तदातः इति। तत्रापि अलन्तधातूनाम् अपि अलन्तधातुषु अपि एतावत् विभाजनं कुर्मः। अलन्तधातोः अपि एतावत् विभाजनं कुर्मः। अतुपदा धातवः इतुपदा इति। तत्र अतुपदा धातवः अतुपदा धातुविषये गतवर्गे चर्चा समाप्तः। के अतुपदा धातवः, तेषां रूपाणि कथं भवति इति गतवर्गे अस्माभिः दृष्टवन्तः। पद इति धातोः आरभ्य अन्ये धातवः अस्माभिः दृष्टाः एव गतवर्गे किल? यथा शक् धातुः, अन् धातुः, रद् मन् तप शप नभ असु इति एते धातवः इति
इति एते इति एते अतुपदा धातवः सन्ति अस्मिन् गणे तेषां रूपाणि सार्वधातुकरूपाणि दृष्टवन्तः कथं लट् रूपं लङ् रूपं लोट् रूपं लिङ् रूपं भवति इति दृष्टवन्तः आम् किल अद्य इत्युपदा धातुविषये चर्चां कुर्मः इत्युपदा इत्युक्ते किम् उपदावर्णः अङ्गकार्य वदतु उपदावर्णः कः भवति अङ्गकार्य भवति इकारः इकारः रस्स इकारः उपधावर्णः भवति इत् उपध धातवः न तु उपदा इत् उपध धातवः इत्युक्ते किम् इदुपद धातवः अकारः उपदा यस्य धातोः सः धातुः अदुपद धातुः बहुवचने अदुपद धातवः इकारः उपदा यस्य धातोः सः इदुपद धातवः बहुव्रीहि समासः इतोपि समासः एव इत् उपध धातवः उदाहरणार्थं पश्यतु अत्र निष्विदा इति एकः धातुः अस्ति कीदृशः धातुः एषः कुत्र दृश्यते निष्विदा इति रूपं धातुपाठे किल धातुपाठे महर्षिणा पाणिनिमहर्षिणा दत्ताः धातवः सन्ति 2,000 धातवः तत्र अस्ति द्व्यादिगणे निष्विदा इति धातुः अनुबन्धसहित धातुः वदतु किमुक्तवान् आदुपद दीर्घ आदुपद दीर्घ कथं भवति इत्युक्ते इत् तकारः तपरः तत्करोति तपरः तत्कालस्य इति केवलं ह्रस्ववर्णस्य एव स्वीकरणं भवति न तु आकारः यदि आकारः अस्ति चेत् आदुपद इति वक्तुं शक्यते किन्तु आकार उपदा आकार आदुपदा धातुः चिन्तयामि अस्मिन् गणे नास्ति इति अस्ति चेत् पश्यामः इदुपदा धातवः निष्विदा इति धातुः अस्ति एकः धातुः यदि किञ्चित् क्लिष्टम् अस्ति चेत् कृपया वदतु संस्कृतम् अवगम्यते वा न अवगम्यते इति अहं न जानामि संस्कृते एव वदामि अवगम्यते वा न अवगम्यते कृपया वदतु यदि न अवगम्यते वदतु आङ्ग्लभाषायामपि वदामि किञ्चित् वदतु रमा वाचस्पति can you repeat once again please संस्कृते एव अहं वदामि यदि अवगमने किञ्चित् क्लिष्टं भवति चेत् कृपया अवगमने किञ्चित् क्लिष्टं भवति चेत् कृपया पृच्छतु आङ्ग्लभाषायां पुनः एकवारं वदामि संस्कृतं पश्य संस्कृतं पश्यामः ओके संस्कृतं सम्भाषणं सम्यक् भवति किल संस्कृते एव वाचस्पति भवान् I can understand. I understand what you are saying, but Very to good. me, to speak in Sanskrit is more difficult. You have to try. प्रयत्नः कर्तव्यः प्रथमम् आम् न इति उक्त्वा आम् अवगतं मया अवगतम् अवगच्छामि इति वदतु क्लिष्टं नास्ति यथा आङ्ग्लभाषायां प्रश्नः पृच्छति Which class you are studying? कस्मिन् कक्षायां भवान् पठति? Answer would be I study in this class. Which class you are studying? The same thing you pick up from the question. Similarly, Sanskritam. Aham panchama kakshayam patami. I study in 5th class. Same way you take from my question and answer. यथा आङ्ग्लभाषायाम् उत्तरस्य प्रश्नस्य उत्तरं भवति तद्वदेव अत्रापि मम प्रश्नात् एव शब्दान् स्वीकृत्य तदेव उत्तररूपे वदतु मया किं पृष्टम् अवगम्यते वा नावगम्यते इति पृष्टं वदतु अवगम्यते
सम्यक् अवगम्यते, तत् कापि समस्या नास्ति, कृपया संस्कृते एव वदतु, अवगम्यते, तदेव तदेव उत्तरम्, अवगम्यते, एकवचन, एकशब्दः एव, एकः एव शब्दः, अवगम्यते, अंडर्स्टूड। ओके, तत्र पश्यतु, निष्विदा इति धातुः अस्ति, तत्र कीदृश धातुः? औपदेशिक धातुः किल? धातोः निषिद निषिद हा? निषिद निषिद किमर्थः? निष्विदा, निष्विदा निष्विदा। इति निष्विदा इति युक्ते गात्र प्रक्षरणे इत्यर्थः। गात्र इति युक्ते किम्? अहं लिखामि अत्र। गात्र प्रक्षरणे इति अर्थः। गात्र इति युक्ते किम्? सीदन्ति मम अङ्गानि, अंगानि, लिम्स, सीदन्ति मम गात्राणि, मुखं च परिशुष्यति, वेपतुश्च शरीरे में रोमहर्ष जायते इति कुत्र अस्ति? पंचमी प्रथम योग भगवद्गीते प्रथम अध्याये प्रथमं वक्तव्यं भगवद्गीतायां प्रथमाध्याये सप्तमी प्रथमाध्याये श्लोकः अस्ति अंतिम श्लोक अन्ते अस्ति, न तु अन्तिमश्लोकः, अन्ते, प्रथमाध्यायस्य अन्ते अस्ति, न तु अन्ते, अन्ते इति वक्तुं न शक्यते, मध्ये अध्याये कति श्लोकाः सन्ति चिन्तयामि? 47 श्लोकाः सन्ति, 47 किल? कति श्लोकाः सन्ति प्रथमाध्याये चिन्तयामि? 7 भगवद्गीता पुस्तकम् अस्ति वा? 47 श्लोकाः सन्ति इति चिन्तयामि। तत्र एषः श्लोकः मध्ये अस्ति, चिन्तयामि 25 अथवा 20तम श्लोकः इति, तत्रैव मध्ये एव अस्ति। अर्जुनः उक्तवान्, सीदन्ति, सः स्वजनं दृष्ट्वा युद्धक्षेत्रे भगवन्तं कृष्णं प्रति उक्तवान्, सीदन्ति मम गात्राणि, मुखं च परिशुष्यति इति। तत्र अस्ति सीदन्ति मम गात्राणि, गात्राणि इत्युक्ते मम शरीरस्य अंगानि, लिम्स। अत्र स्विदा इति धातोः अर्थः गात्र प्रक्षरणं, गात्र प्रक्षरणे अर्थे धातुः एषः धातुः प्रयुज्यते। गात्र इत्युक्ते अंगानि, प्रक्षरणम् इत्युक्ते किं? स्वेट्, स्वेदनं, तदेव स्वेट्टर् इति आङ्ग्लभाषायाम् अस्ति किल, स्वेट्टर्, तदेव स्विद् इति धातोः एव स्विद्यति, स्वेट्टर् इति आङ्ग्लभाषायां वर्तते। गात्र प्रक्षरणे, अत्र एतद् वदतु, अत्र इत् वर्णाः के इत् वर्णाः सन्ति धातौ? अस्मिन् धातौ अनुनासिक आकारः वक्तुं शक्यते। आ इति अनुनासिक आकारः इत् प्रकरणः, इत् वर्णः अस्ति। कथं, केन सूत्रेण? उपदेशे अजनुनासिक इति सूत्रेण अनुनासिक आकारस्य इत् संज्ञा भवति। अतः तस्य किं भवति? लोपः भवति, अपनयनं भवति, अदर्शनं भवति, अश्रवणं भवति किल? अन्य इत् वर्णः कः? वाचस्पति, भवान् वदतु। अस्मिन् अन्य इत् वर्णः अस्ति वा? कति इत् वर्णाः सन्ति धातौ?
कति इत् वर्णाः? वर्ण हाँ एकः एव हाँ अस्ति। कति? एक एकः एव एक अस्ति। टेल्, कः वदतु। एव अस्ति। ओन्ली वन्, एकः एव इत् वर्णः अस्ति। एकः एव इति वर्णः अस्ति। अस्ति। अतः इक् वर्णस्य क्षम्यताम्, इत् वर्णस्य लोपः भवति। लोपं कृत्वा स्वित्, अनन्तरं किं भवति वदतु वाचस्पति। धात्वादेः शः सः तेन किं भवति? मूर्धन्य षकार सकार सकार भवति। मूर्धन्य षकारस्य चकारस्य स्थाने सकारः आदेशः भवति। सी वेरी सिंपल थिंक, already in the vritti and all we have seen the sutra. अस्माभिः सूत्र वृत्तौ दृष्टमेव। स्थानी मूर्धन्य षकारः भवति। मूर्धन्य षकारः स्थानी, अतः षष्ठी विभक्तौ वक्तव्यम्। मूर्धन्य षकारस्य कः आदेशः? आदेशः तु प्रथमा विभक्ति भवति। कः आदेशः? सकारः। मूर्धन्य षकारस्य स्थाने सकारः आदेशः भवति। वक्तुं शक्यते किल? Yes or no? Simple. That you can tell. But I will ask something more. Then we have to say specific, then you have to tell more. मूर्धन्य षकारः कुत्र भवितव्यम्? आदौ वा, अन्ते वा, मध्ये वा? मध्ये स्थितस्य मूर्धन्य षकारस्य सकार आदेशः भवति वा? अथवा अन्ते स्थितस्य मूर्धन्य षकारस्य सकार आदेशः भवति वा? धात्वादेः शः सः सूत्रेण। आदिस्त प्रथम वर्णस्य शकारस्य। यदि शकारः धातौ प्रथम वर्णः अस्ति, सः शकारः किं भवति? सकारः भवति। इत्युक्ते शकारस्य स्थाने सकारः आदेशः भवति। तेन स्विद् इति रूपं निष्पद्यते किल? स्विद् अवगम्यते? इदानीं स्विद् प्लस् लट्, कस्मिन् अर्थे लट् प्रयुज्यते? लट् इत्युक्ते किम्? वर्तमाने लट्। वर्तमाने अर्थे लट् लकारः कुत्र भवति? धातोः परः वा धातोः पूर्वं वा? धातोः परः भवति। परः इत्युक्ते पश्चात्, अनन्तरमेव, न तु पूर्वं भवति। यदि शकटम् अस्ति, तत्र ऋषभस्य योजनं कुत्र भवति? शकटस्य पूर्वभागे वा उत्तरभागे वा? शकटम् अस्ति, शकटः अस्ति, काट् अस्ति। ऋषभस्य योजनं, तेन सह ऋषभस्य योजनं कुत्र भवति? पूर्वं भवति। यू प्लेस बिफोर द कार्ड और आफ्टर द कार्ड, बिहाइंड द कार्ड इट इज प्लेस्ड। तद्वत् अत्रापि cart is there, you tie the rishabha to the cart. Where you place the rishabha, the bull, which pulls the पूर्वं। पूर्वम् इत्युक्ते यदि घटः अस्ति, तत्र यदि अत्र धातुः अस्ति, धातोः परः। तद्वत् अत्रापि धातोः परः लट् प्रत्ययः भवति, न तु पूर्वम्। वर्तमाने लट् प्रयुज्यते। इदानीं लट् प्लस् सिप् इति उदाहरणार्थं सिप् प्रत्ययः कोऽपि भवतु, सिप् वा तिप् वा कोऽपि भवतु, किं भवति अत्र? सिप् तिप् मिप् प्रत्ययः कोऽपि भवतु। कर्तरि सार्वधातुके
दिवादिभ्यः शन इति सूत्रेण सूत्रस्य दिवादिभ्यः शन Sh- सूत्र संख्या का sh- 31 tri eka navashatiः नवषष्टितम सूत्रम नव नवषष् अथवा एकोनसप्तति yeah 70 -1 एकोनसप्ततितम सूत्रम एकोनसप्ततितम अत्र स्विद् शन प्रत्यये कृते स्विद् तस्य नाम किम् स्विद् इति धातुः अस्ति तस्य नाम किम् शिन् प्रत्यये कृते प्रत्ययस्य कृते अङ्गम् अङ्गसंज्ञा भवति शन इति कीदृशः प्रत्ययः सार्वधातुकप्रत्ययः वा आर्धधातुकप्रत्ययः अर्धधातुक सार्वधातुक सार्वधातुक शित्वात् सार्वधातुक अत्रापि शकारः इत्वर्णः नकारः अपि इत्वर्णः एव नकारः अलन्त्यम् इति सूत्रेण कित् भवति शकारः लशक्वदतिते इति सूत्रेण लशक्वदतिते इति प्रथमाध्याये तृतीयपादस्य अष्टतम सूत्रम् अलन्त्यम् इति तृतीय सूत्रम् तेन किं भवति सार्वधातुकप्रत्ययः भवति किन्तु अपित् भवति तेन किं भवति अङ्गकार्यं भवति वा उपधावर्णः कः उपधावर्णः तु ह्रस्व इकारः एव इकारस्य स्थाने एकारः गुणादेशः भवति वा न भवति न भवति न भवति किमर्थं न भवति श्याम् अपित् अस्ति शन प्रत्ययः अपित् अस्ति अपित्वात् इति च सार्वधातुक अपित् प्रत्ययः ङित्वत् भवति ङित् प्रत्ययः अस्ति चेत् अङ्गकार्यं न भवति गुणादि अङ्गकार्यं न भवति एव अतः एव अङ्गकार्यम् अत्रापि न भवति तेन किं भवति स्विद् प्लस् केवलं योजनमेव करणीयं किं करणीयं योजनमेव मेलनमेव करणीयम् अङ्गकार्यं न भवति मेलनमेव करणीयं मेलनं कृत्वा किं रूपम् अस्ति इदानीं स्विद्य इति रूपम् अस्ति किल किं रूपं स्विद् प्लस् स्विद्य एतत् किं सिप् प्रत्ययानां कृते वदतु सिप् प्रत्ययस्य कृते किमस्ति स्विद्य सिप् प्रत्ययस्य कृते स्विद्य अङ्गं भवति किल अङ्गं भवति कीदृशम् अङ्गं कीदृशमङ्गं कीदृशमङ्ग वाट् टैप् आफ् अङ्ग कीदृशम् अङ्गम् अदन्त अङ्गं किल अदन्त अङ्गम् अत्र सिप् इति सार्वधातुक पित् प्रत्ययः शन प्रत्ययवत् न तु अपित् अत्र सार्वधातुक पित् प्रत्ययः अस्ति यदि सार्वधातुक प्रत्ययः अथवा अर्धधातुक प्रत्ययः भवति अङ्गस्य कार्यं भवति किल अङ्गकार्यं भवति किल अत्र किम् अङ्गकार्यं भवति अङ्गकार्यं न भवति किमर्थं न भवति नास्ति वदतु इक्वर्णः नास्ति इक्वर्णः नास्ति कुत्र अन्ते इक्वर्णः नास्ति अपि च किम् आल्सो उपधायाम् अपि उपधावर्णः अपि न तु ह्रस्व इक्वर्णः
अत्र उपधावर्णः कः अन्त्यवर्णः अकारः व्यञ्जनं व्यञ्जनम् अस्ति न तु ह्रस्वैकवर्णः अतः यद्यपि प्रत्ययः सार्वधातुक पित् प्रत्ययः तथापि अङ्गकार्यं न भवति अदन्तत्वात् अदन्त अङ्गत्वात् किल अतः किं करणीयं केवलं मेलनम् एव करणीयं सन्धिकार्यमपि न भवति सन्धिकार्यं किमर्थं न भवति सन्धिकार्यं कदा भवति स्वरयोः सन्धिकार्यं भवति यदि स्वरः पश्चात् परः अन्यस्वरः अस्ति चेत् स्वरयोः मध्ये सन्धिकार्यं भवति अथवा किञ्चित् विशेषण व्यञ्जन सम्बन्धी सन्धिकार्यं भवति किन्तु अत्र सन्धिकार्यमपि न भवति अतः केवलं किं करणीयं मेलनमेव करणीयं मिलित्वा स्विद्यसि इति रूपं सिद्ध्यति किल very simple I am talking very simple sanskritam not very complicated at all you can easily follow svidyasi svidyasi kah svidyasi सिद्ध्यसि tvam very good tvam svidyasi त्वं सिद्ध्यसि ramah svidyati ramo svidyatah ramah स्विद्यन्ति त्वं स्विद्यसि युवां स्विद्यतः यूयं स्विद्यत अहं स्विद्यामि स्विद्यामि आवां स्विद्यावः द्यावः वयं स्विद्यामः तद्वत् लङ् रूपं किं लङ् रूपं कथं भवति लङ् रूपाणि कानि वदतु वाचस्पति भवानेव वदतु लङ् रूपाणि स्विद् धातोः लङ् रूपाणि वदतु अस्विद्यात् अस्विद्याताम् अस्विद्यन् अस्विद्याः अस्विद्याताम् अस्विद्यः अस्विद्यः अस्विद्यतम् अस्विद्यत अस्विद्यम् अस्विद्याव अस्विद्याम अस्विद्यत क्षम्यताम् अस्विद्यत परस्मैपदी धातुः किल अस्विद्यत वदतु पुनः एकवारं वदतु अस्विद्यताम् अस्विद्यन् अस्विद्यन् भवति अस्विद्यन् मध्यमपुरुष एकवचनम् अस्विद्यः अस्विद्यः अस्विद्यतम् अस्विद्यतम् अस्विद्यत अस्विद्यत अस्विद्यम् अस्विद्यम् अस्विद्याव अस्विद्यम् अस्विद् द्याव द्याव अस्विद्याम अस्विद्याम इति अहम् अस्विद्याम वयम् अस्विद्याम क्षम्यताम् अहम् अस्विद्यम् लोट् रूपं किं लोट् रूपं वचस् राम धातुः परस्मैपद क्षम्यताम् परस्मैपद रूपाणि वदतु सिद्ध्यतु सिद्ध्यतां सिद्ध्यन्तु स्विद्यतु सिद्ध्यतां स्विद्यताम् सिद्ध्यन्तु स्विद्यन्तु स्विद्य स्विद्य सिद्ध्यतं स्विद्यतम् सिद्ध्यत स्विद्यत अहम् सिद्ध्यानि अहं स्विद्यानि अहं सिद्ध्यानि अवां सिद्ध्याव स्विद्या आनि आवां स्विद्याव वयं वयं सिद्ध्याम वयं स्विद्याम अत्रापि स्विद्यानि एते सर्वे आनीयावाम पित् सार्वधातुक
प्रत्ययाः भवतु अत्र अत्रापि अङ्गकार्यं न भवति एव अदन्तङ्गत्वात् अङ्गकार्यं न भवति एव इदानीं लिङ् रूपं शरण्जी आ, शरण्जी बाहुवचनम् उत्तमपुरुषः बाहुवचनम् एक दोषः अस्ति या स्विद्याम स्विद्याम वदतु संस्कृते वदतु किम् उक्तवान् वदतु विद्याम् किम् उक्तवान् मकार आदेशः कुत्र अन्तिम अक्षरः अक्षरस्य मकार आदेशः भवति अत्र आदेशः कपि नियमः अस्ति वा अत्र न तु सूत्रं कः आदेशः कुत्र अस्ति कुत्र दोषः अस्ति वदतु सम्यक् वदतु अत्र कति पदानि सन्ति 9 पदानि क्रियापदानि सन्ति कस्मिन् पदे दोषः अस्ति सम्यक् वदतु अहं न जानामि कः दोषः इति भवान् एव वदतु संस्कृते एव वदतु उत्तमपुरुषे उत्तमपुरुषे स्विद्याव शब्दे शब्दे वकारः तत्र न भवति मकारः भवति उत्तमपुरुष बहुवचने एतावत् वक्तुं शक्यते उत्तमपुरुष बहुवचने स्विद्याव इति रूपम् अशुद्धं रूपं स्विद्याम इति रूपम् एव शुद्धं रूपं तत्र दोषः अस्ति किल तत्र एव दोषः अस्ति किं करणीयं दोषस्य निवारणं करोतु स्विद्याम किल स्विद्याम रैट् तत्र एव दोषः अस्ति दोषापनयनं क्रियताम् सो तत्र स्विद्याम इति रूपं भवतु लट्लकाररूप तत्रापि एकनिमिषं तत्रापि किं भवति सर्वे अत्र स्विद् इति परस्मै पदधातुः एव अतः सर्वत्र परिवर्तनं करणीयम् आत्म तु आत्मनेपद परस्मैपदरूपाणि अत्रापि परस्मैपदरूपाणि अत्रापि परस्मैपदरूपाणि लट्लकाररूपं मुक्तमेव स्विद्यति एकनिमिषं स्विद्यति स्विद्यसि स्विद्यामि अत्र उत्तमपुरुष स्विद्यति स्विद् यतः स्विद्यन्ते किल रूपं किं रूपं स्विद्यन्ति किमर्थं स्विद्यन्ते न भवति तितः आत्मनेपदानां ते इति सूत्रेण अन्ते भवति किल परस्मैपदरूपाणि अत्र धातुः परस्मैपदधातुः कथम् अन्ते भवति न भवति स्विद्यन्ति एव किल स्विद्यसि तद्वत् स्विद्यसि स्विद्यतः स्विद्यत स्विद्यामि किल स्विद्यामि स्विद्यावः स्विद्यामः इति रूपम् इदानीं वाचस्पति भवान् लिङ् रूपं वदतु स्विद्येत् स्विद्येता स्विद्येयुः स्विद्येः स्विद्येतं स्विद्येत स्विद्येयं स्विद्येव स्विद्येम पुनः एकवारं वदतु स्विद्ये स्विद्येत् स्विद्येतां
स्विद्ये या यातं न No, no, yeah. या न भवति स्विद्येताम् एव स्विद्ये स्विद्येतां स्विद्येरन् किल स्विद्येयुः स्विद्येयुः रन् कदा भवति रन् रन् आत्मनेपद अस्ति आत्मनेपद किन्तु प्रथमपुरुष परस्मैपद अस्ति परस्मैपद प्रथमपुरुष बहुवचनरूपं रन् अत्र परस्मै धातुः परस्मैपदी धातुः कथं रन् भवति न भवति स्विद्ये स्विद्येतां स्विद्येयुः अनन्तरं स्विद्येः स्विद्येः स्विद्येतं स्विद्येतं स्विद्येत स्विद्येत स्विद्येयं स्विद्येयं स्विद्ये स्विद्येयं स्विद्येव स्विद्येव स्विद्येम स्विद्येम इति रूपम् इति लिङ्लकाररूपाणि शरणजी वदतु उत्तमपुरुष एकवचने शब्दस्य दोषः अस्ति अस्ति वा किं दोषः कः दोषः क्षम्यतां कः दोषः अस्ति वदतु मया न दृष्टं कोऽपि दोषः मया न दृष्टं कोऽपि दृष्टः कोऽपि दोषः अत्र एकः अक्षरः न अस्ति कः कुत्र कः दोषः अस्ति संस्कृते एव वदतु कः दोषः अहं जानामि कः दोषः इति किन्तु भवान् वदतु य अक्षरः य इति य इति अक्षरः य इति न तु अक्षरः ओके य अस्ति वदतु अक्षरः य इति अक्षरः नास्ति कुत्र मकरपूर्व पूर्व see it's in English okay in English how do you communicate try in English how do you say there is a ya missing before ma same thing Sanskritam just you have to locate there atra kati padani santi nava kriya padani santi kutra doshah asti लिंग लकारे उत्तम पुरुष एकवचने वदतु देन लिंग लकारे उत्तम पुरुष एकवचने यस उत्तम पुरुष एकवचने मकार पूर्वे अन्त्यवर्णः मकारः अस्ति तत्पूर्वं मकारात् पूर्वः यः यकारः अस्ति तत् अत्र नास्ति यत् यकारः भवति तद् अत्र नास्ति अन्त्यवर्णः अन्त्यात् मकारात् पूर्वं यकारः भवितव्यः तत् नास्ति सः दोषः ओके अथवा सिंपल already said we think so much in speaking Sanskritam लिंग लकार उत्तम वर्ष रूपं स्विद्येयम् इति रूपं न तु स्विद्येयं दोषः simple that's what you want to communicate right
Um, लिङ्लकार उत्तमपुरुष एकवचनरूपं स्विद्येयं न तु स्विद्येम् स्विद्येम् स्विद्यम् इति क्रियापदं नास्ति स्विद्येयम् एव simple then I will understand you have communicated what to be communicated simple right or you want to say specifically स्विद्येम् इति पदम् अशुद्धं पदं तत्र मकारः अस्ति अन्ते तत्पूर्वं य अस्ति तत् अत्र तत्र नास्ति तदेव दोषः right right. yes that letter okay I want to make it more complicated and then but simple you can say vidyayam iti rupam shuddham rupam vidyayam iti ashuddham rupam therefore kripaya kim karaniyam please do the correction how do you say please do the correction we have seen Correction? all these words before Durita? what How do you say correction? yeah, that's what we have seen. Correction, the word, it's not something new. We have already, all these things we have heard. Shuddhi Sanshodhanam Kuru or Shuddhi Kuru. Simple. Shuddhi Kurvantu. Simple. Shuddhi Kurvantu, you can say. Svidhyayam Kripaya Shuddhi Kurvantu. Simple. Shuddhi Kuru. Shuddhi Karotu. Or Shuddhi Kurvantu. Bhagavachanam can use for when you talk to the teacher or someone respectfully, you can use Bhagavachanam Shuddhi Kurvantu. Right? Artha Samshodhanam Kriyatam. Svidhyayam iti rupam. Right? Okay. Fine. We'll stop here. Only one dhatu. Just Sanskritam only. Yeah. It's okay. Nothing bad. Very nice. You didn't lose anything. It's good. So try speaking like that slowly. It will come. Otherwise, Sutra, the rules in general, knowing and not able to speak, communicate in Sanskritam, it's a big, it's a, we are like, we feel like dumb person, not able to speak. Ba, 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 ba. What's the use then? Huh? Everything is there, but ba, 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 ba. That is very sad. Oh? So it comes by practice. You do it. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om. First, we have to remove the inhibition of that I don't know. That's a big inhibition. You know it. There are a lot of words. Keep just read some simple words. Vyahara in the language what we use. Starting from Suprabhatam, good morning, good afternoon. So starting from that onwards. Okay. Dhanyavada. Dhanyavada.